श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चपञ्चाशः सर्गः। वज्रदंष्ट्रं हतं श्रुत्वा वालिपुत्रेण रावणः बलाध्यक्षम् उवाचेदं कृताञ्जलिमवस्थितम्। शीघ्रं निर्यान्तु दुर्धर्षाः राक्षसा भीमविक्रमाः अकम्पनं पुरस्कृत्य सर्वशस्त्रप्रकोविदम्। एष शास्ता च गोप्ता च नेता च युधि सम्मतः भूतिकामश्च मे नित्यं नित्यं च समरप्रियः। एष जेष्यति काकुत्स्थौ सुग्रीवं च महाबलं वानरांश्चापरान् घोरान् हनिष्यति परन्तपः। परिगृह्य सताम् आज्ञां रावणस्य महाबलः बलं संत्वरयामास तदा लघुपराक्रमः। ततो नानाप्रहरणाः भीमाक्षा भीमदर्शनाः निष्पेतो रक्षसां मुख्याः बलाध्यक्षप्रचोदिताः। रथम् आस्थाय विपुलं तप्तकाञ्चनकुण्डलः मेघाभो मेघवर्णश्च मेघस्वनमहास्वनः राक्षसैः संवृतो भीमैः तदा निर्यात्य कम्पनः। न हि कम्पयितुं शक्यः सुरैरपि महामृते आकम्पनस्ततस्तेषाम् आदित्य इव तेजसा। तस्य निर्धावमानस्य संरब्धस्य युयुत्सया अकस्माद्दैन्यमागच्छत् हयानां रथवाहिनाम्। व्यस्फुरन्नयनं चास्य सौयं युद्धाभिनन्दिनः विवर्णो मुखवर्णश्च गद्गदश्चाभवत्स्वनः। अभवत् सुदिने चापि दुर्दिनं रूक्षमारुतम् ऊचुः खगा मृगाः सर्वे वाचः क्रूरा भयावहाः। ससिंहोपचितस्कन्धः शार्दूलसमविक्रमः तानुत्पातान् अचिन्त्यैव निर्जगाम रणाजिरम्। तदा निर्गच्छतस्तस्य रक्षसः सह राक्षसैः बभूवसु महान्नादः क्षोभयन्निव सागरम्। तेन शब्देन वित्रस्ता वानराणां महाचमूः द्रुमशैलप्रहरणा योद्धुं समवतिष्ठत। तेषां युद्धं महारौद्रं संजग्ने हरिरक्षसां रामरावणयोरर्थे समभित्यक्तजीविनाम्। सर्वे ह्यतिबलाः शूराः सर्वे पर्वतसन्निभाः हरयो राक्षसाश्चैव परस्परजिघांसवः।
तेषां विनर्दतां शब्दः संयुगेतितरस्विनां शुश्रुवेषु महान् क्रोधात् अन्योन्यम् अभिगर्जताम् रजश्चारुणवर्णाभं सुभीमम् अभवद्भृशम् उद्भूतं हरिरक्षोभिः संरुरोध दिशो दश अन्योन्यं रजसा तेन कौसेयोद्धूतपाण्डुना संवृतानि च भूतानि ददृशुर्नरणाजिरे न ध्वजा न पताका वा वर्म वा तुरगोऽपि वा आयुधं स्यन्दनमपि ददृशे तेन रेणुना शब्दश्च सुमहांस्तेषां नर्दताम् अभिधावताम् श्रूयते तुमुले युद्धे न रूपाणि चकासिरे हरिनेव सुसंक्रुद्धाः हरयो जघ्नुराहवे राक्षसाश्चापि रक्षांसि निजघ्नुस्तिमिरे तदा परांश्चैव विनिघ्नन्तः स्वांश्च वानरराक्षसाः रुधिरार्द्रां तथा चक्रुः महीं पङ्कानुलेपनाम् ततस्तु रुधिरौघेण सिक्तं व्यपगतं रजः शरीरशवसंकीर्णा बभूव च वसुन्धरा द्रुमशक्तिशिलाप्रासैः गदापरिघतोमरैः हरयो राक्षसाश्चैव जघ्नुरन्योन्यमोजसा बाहुभिः परिघाकारैः युध्यन्तः पर्वतोपमाः हरयो भीमकर्माणः राक्षसान् जघ्नुराहवे राक्षसास्त्वपि संक्रुद्धाः प्रासतोमरपाणयः कपीन् निजघ्निरे तत्र शस्त्रैः परमदारुणैः अकम्पनः सुसंक्रुद्धः राक्षसानां च मूपतिः संहर्षयति तान् सर्वान् राक्षसान् भीमविक्रमान् हरयस्त्वपि रक्षांसि महाद्रुममहाश्मभिः विदारयन्त्यभिक्रम्य शस्त्राण्याच्छिद्य वीर्यतः एतस्मिन्नन्तरे वीराः हरयः कुमुदो नलः मैन्दश्च द्विविधः क्रुद्धाः चक्रुर्वेगम् अनुत्तमम् ते तु वृक्षैर्महावेगाः राक्षसानां च मुमुखे कदनं सुमहच्चक्रुः लीलया हरियूथपाः ममन्थो राक्षसान् सर्वे वानरा गणशो भृशम् इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 55 सर्गः।